नमो नमः भ्रातरः भगिन्यश्च। अधुना मया शिवानी भ्रातृ शिवानी भगिनी महोदयाभिः उक्तस्य गुरुमहिमनः उपरि कानिचित् वाक्यानि श्रुतानि, अतीव सारगर्भकाणि सन्ति एव। मया एवमेव ज्ञातं यत् अस्माकं साप्ताहिकः विषयः अस्ति गुरुपूर्णिमा, तस्य विषयस्य उपरि महोदया उक्तम्। अतीव साधु अस्ति, अस्माकम् अज्ञानताकारणात् एव कार्यव्यस्तताकारणात् एव यत्किमपि भवतु अस्माकम् अगोचरीभूतं ज्ञानम् अभवत्। अस्तु, मया अधुना ज्ञातम्, अहमपि अस्मिन् विषये स्वस्वल्पम् आत्मनः स्वस्य अनुभवमेव संयोजयितुम् इच्छामि। एवम् अस्ति, गुरुपूर्णिमा अतीव पावनं दिनमस्ति, यस्मिन् दिने गुरोः व्यासदेवस्य जयन्ती इति मान्यते। यत् मम स्मरणं भवति, अस्माकं यदा अहं विश्वविद्यालये पठामि स्म तस्मिन्नेव समये कदाचित् गुरुपूर्णिमायाः आयोजनम् अपि भवति स्म। अधुना वयसाधिक्यात् अथवा भ्रमः भवति न जाने, परन्तु गुरुपूर्णिमायाः आयोजनम् एव भवति स्म। यदि दोषः भवति चेत् अस्माकं मित्राणि संशोध्य एव पुनः चेत् कथयिष्यति। अहम् अतीव प्रसन्नतां प्राप्स्यामि इति मङ्क्ष्यामि, तदा एव अतीव आनन्दितः भविष्यामि। अस्तु, एव गुरुपूर्णिमा अतीव पावनं दिनमस्ति। भगवान् व्यासः एव गुरुणां गुरुरूपेण कथ्यते। वेदानां पठन वेदानाम् अभ्यासे पठने एव पुरुषाणाम् उच्चजातीनाम् एव अधिकारः आसीत्, परन्तु स्त्रीणाम् अधिकारः एव वेदाध्ययने नासीत्। भगवान् व्यासः नरदेहं धारणं कृत्वा, भगवान् व्यासः एव विष्णुः अवतारः, सः नरदेहधारणं कृत्वा एव भूमौ अवततार। कारणम् आसीत् स्त्रीजनेभ्यः शूद्रादिभ्यः जनेभ्यः एव पुराणादिकं ज्ञानजालम् एव सर्वोत्तमनिधिरूपेण उपहाररूपेण प्रदातुं, तेषां ज्ञानवर्धनाय एव पुराणानि तेन लिखितानि, महाभारतमपि तेन लिखितम्। एतेषां ग्रन्थानां पठने पूर्वमेव स्त्रीणाम् अधिकारः नासीत्, वेदानां पठने स्त्रीणाम् अधिकारः नासीत्, परन्तु यदा व्यासेन पुराणानि लिखितानि, वेदानामेव सारः कथामाध्यमेन एव पुराणेषु वर्णितम् अस्ति, भगवान् व्यासेन एव सम्यक्तया
विस्तार रूपेण लिखितं यत् अतीव रोचकं रुचिकरं रमणीयम् अस्ति। अधुनापि वेदस्य भाषा कदाचित् काठिन्यं भवति, सर्वे न वदन्ति, परन्तु पुराणानां भाषाः सर्वे एव वदन्ति। स्त्रीणां कृते, वैश्यानां कृते, शूद्राणां कृते एव व्यासमहोदयस्य लेखाः एव उद्दिष्टः आसन्। ततः प्रवृत्ति एव सर्वे पुराणानि पठित्वा वेदोपनिषदां सारज्ञानम् अपि प्राप्नुवन्ति। गुरु, अतः महाभारतस्य पुष्पिकायां गुरुवन्दनाप्रसङ्गे एव व्यासस्य वन्दना अपि संयोजिता अस्ति। यथा नमस्ते तु व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्रम् येन त्वया भारततैलपूर्णं प्रज्वलितज्ञानमय प्रदीपः। अत्र नमस्ते तु व्यासविशालबुद्धे, व्यासः विशालबुद्धरूपेण एव प्रशंसितमस्ति। स प्रस्फुटितकमलमिव नेत्रवान् अस्ति, तेन भारततैलपूर्णः महाभारतरूपी महाभारतरूपकं पुराणं लिखित्वा ज्ञानमयदीपकम् एव सर्वकालस्य कृते यथा तेन उद्दीप्तम्। सत्यमेव महाभारतस्य रचनायै व्यास एव परमवन्दनीयः अस्ति। व्यासः एव विष्णुः अवताररूपेण कथ्यते। अनेकैः दार्शनिकैः, अनेकैः विद्वद्भिः अस्माकं पुराणेषु एव व्यासः विष्णुः अवतारः एव अस्मिन् विषये कथितमस्ति। अस्तु, गुरोः माहात्म्यं सर्वोपरि वर्तते। यस्य जन्मदिनं भवतु तत् भिन्नम् अस्ति, परन्तु गुरोः पूर्णिमा एव गुरोः माहात्म्यं प्रकटयति। गुरुं विना न